नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतौ वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नरो निरो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सुवरों गणादिं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्थेन्दुरसितं तारेण रुद्धम् एतत्तवन्मनस्त्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादस्तन्धानं समुङ्गिता सन्धिः सैषा गणेशविद्या गणकऋषिः निश्चिद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुयुक्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च शिष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः गणपतये नमस्ते लम्बोदर एकदन्ताय विघ्नविनाशिने श्रीवरदमूर्तये नमो नमः। ॐ गणपतये नमः वस्त्रं समर्पयामि ॐ गणपतये नमः यज्ञोपवीतं समर्पयामि ॐ गणपतये नमः आभरणानि समर्पयामि ॐ गणपतये नमः गन्धं समर्पयामि गन्धस्योपरि कुङ्कुमं समर्पयामि गन्धद्वारान्दुरादर्शान् नित्यपुष्टाङ्गरीषिणी ईश्वरी त्वं सर्वभूतानां तामिहोपाह्वये श्रियम् ॐ गणपतये नमः पुष्पं समर्पयामि पुष्पैः पूजयामि ॐ सुमुखाय नमः ॐ एकदन्ताय नमः ॐ कपिलाय नमः ॐ गजकर्णकाय नमः ॐ लम्बोदराय नमः ॐ विकटाय नमः ॐ विघ्नराजाय नमः ॐ विनायकाय नमः ॐ धूमकेतवे नमः ॐ गणाध्यक्षाय नमः ॐ भालचन्द्राय नमः ॐ गजाननाय नमः ॐ वक्रतुण्डाय नमः ॐ शूर्पकर्णाय नमः ॐ हेरम्बाय नमः ॐ स्कन्दपूर्वजाय नमः ॐ श्रीसिद्धिविनायकाय नमः ॐ श्रीमहागणाधिपतये नमः। अथ धूपम् ॐ गणपतये नमः धूपम् आघ्रापयामि वनस्पतिर्सोद्भूतो
गन्धाढ्यो गन्धोत्तमः आख्रेयः सर्वदेवानां धूपोऽयं प्रतिगृहीताम् धूपानन्तरम् आचमनीयं समर्पयामि अथ दीपम् ॐ गणपतये नमः दीपं सन्दर्शयामि स्वप्रकाशो महादीपः सर्वतः निरापहः सबाह्याभ्यन्तरज्योतिर्दीपोऽयं प्रतिगृह्यताम् दीपानन्तरम् आचमनीयं समर्पयामि अथ नैवेद्यम् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् देवसवितः प्रसुवः सत्यं त्वत्तेन परिशिञ्चामि अमृतमस्तोमृतोपस्तरणमसि ॐ प्राणाय स्वाहा अपानाय स्वाहा यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा नैवेद्यं निवेदयामि नैवेद्यानन्तरम् आचमनीयं समर्पयामि मध्ये मध्ये अमृतपानीयं समर्पयामि सर्वत्र अमृतापिधानवस्य स्वाहा अथ ताम्बूलम् ॐ पूगीफलसमायुक्तं नागवल्लीदलयुतं कर्पूरचूर्णसंयुक्तं ताम्बूलं प्रतिगृह्यताम् पूगीफलकर्पूरताम्बूलं समर्पयामि आचमनीयं समर्पयामि अथ कर्पूरम् ॐ नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते सुलम्बोदरायै कदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमोत्तये नमो कर्पूरनीराजनं सन्दर्शयामि रक्षां धारयामि नमस्करोमि सकलशरीरस्वच्छितम् अनया पूजयां श्रीमहागणपतिप्रियन्तां श्रीमहागणपतिप्रसादसिद्धिरस्तु तथास्तु हर हर नमः पार्वतीपतये हर हर महादेव।